ओम नमो भगवते वासुदेवाय। अथ कदर्योपाख्याने कपिजन्मनि विमानागमनं नाम अष्टाविंशोऽध्यायः। श्रीनारायण उवाच। तन्निशम्य भटा नाह चित्रगुप्तश्चिरं भृशं पूर्वं लोभाविभूतोऽयं पश्चाच्चौर्यमचीकरत्। अतः प्रेतत्वमासाद्य पश्चाद्भवतु वानरः ततश्चाहं प्रदास्यामि बह्वीं नरकयातनाम्। अयमेव क्रमः श्रेयान् धर्मराजगृहे भटाः इत्येवं चित्रगुप्तेन समादिष्टा विभीषणाः। तथा चक्रुर्भटाः शीघ्रं ताडयन्तश्च तं द्विजं प्रेतत्वं प्रापितः पूर्वं कानने विफले द्विजः। निर्जले बहुकालञ्च प्रेतयोनिमवाप्य सः क्षुत्रिभ्यां व्याकुलोऽत्यन्तं बभ्राम गहने वने। प्रेतयोनिगतं दुःखम् अनुभूय ततः परं फलचौर्यसमुद्भूतां कपियोनिमचीगमत्। दिव्ये कालञ्जरे शैले जम्बुखण्डमनोहरे सुशीतलजलच्छाये फलपुष्पसमन्विते। तत्रासीद्देवराजेन निर्मितं कुण्डमुत्तमं सरोवरसमं पुण्यं सत्सेव्यं पापनाशनम्। मृगतीर्थमिति ख्यातं सुराणामपि दुर्लभं यस्मिन् कृतेन श्राद्धेन पितरो यान्ति सद्गतिम्। तत्र दैत्यभयाद्देवा मृगा भूत्वा निरन्तरम् अभिसस्नुर्निरातङ्का मृगतीर्थमतो विदुः। तत्रायं प्रथमं जन्म कापेयं लब्धवान् द्विजः फलचौर्यकृतात् पापाद् आसाद्य मानुषीं तनुम्। नारद उवाच। त्रैलोक्यपावने रम्ये मृगतीर्थे कथं कपिः आवासमकरोद्दुष्टः पापकोटिसमन्वितः। छिन्धि मे संशयं नाथ तपोधनमनोगतं भवादृशां न गोप्यं हि स्वशिष्येषु कदाचन। एवं संचोदिता विप्रा नारदेन तपोनिधिः उवाच परमप्रीतः सत्कुर्वन्नारदं मुनिम्। श्रीनारायण उवाच। कश्चिद् वैश्यो महानासीन् नाम्ना वैचित्रकुण्डलः तत्पत्नी तारका नाम्नी पातिव्रत्यपरायणा। ताबुभौ चक्रतुर्भक्त्या पुण्यं श्रीपुरुषोत्तमं तयोः कृतवतोर्मासो गतः श्रीपुरुषोत्तमः। चरमे हनि सम्प्राप्ते उद्यापनमथाकरोत् सपत्नीको मुदा युक्तः श्रद्धया चित्रकुण्डलः। द्विजानाकारयामास वेदाङ्गपारगान् उद्यापनविधिं कर्तुं सपत्नीकान् गुणान्वितान्। कदर्योऽप्यागमत्तत्र धनलोभेन नारद उद्यापनविधौ पूर्णे संजाते चित्रकुण्डलः। अत्युग्रदानैस्तान् विप्रान् सपत्नीकान् अतोषयत् तुष्टेषु तेषु सर्वेषु भूयसीं दक्षिणामदात्। तद्दत्त भूयसी तुष्टा अन्ये विप्रागृहान् ययुः अतिलुब्धः कदर्यस्तु रुदंस्तस्थौ तदग्रतः। विनयावनतो भूत्वा स गद्गदमुवाचः चित्रकुण्डलवैश्येष भगवद्भक्तिभासुर। पुरुषोत्तमव्रतं सम्यक् भवता विधिना कृतं न तथा च कृतं केन कुत्रापि पृथिवीतले। भवानद्य कृतार्थोऽस्ति भाग्यवान् अस्ति सर्वथा तत्त्वया परया भक्त्या सेवितः पुरुषोत्तमः। धन्यस्तव पिता धन्या माता च पतिदेवता याभ्यामुत्पादितः पुत्रस्त्वादृशो हरिवल्लभः। धन्याद्धन्यतरश्चायं मासः श्रीपुरुषोत्तमः यत्सेवनादवाप्नोति ह्यैहिकामुष्मिकं फलम्।
दृष्ट्वा हि तावकीं पूजां चकितोऽहं विशाम्पते। अहो त्वया महत्कर्म कृतमेतन्न संशयः। अन्येभ्यो ब्राह्मणेभ्यश्च धनं दत्तं बृहन्मुदा, न ददासि कथं मह्यं भाग्यहीनाय भूरिदम्। इति विज्ञापितस्तेन तस्मै धनमदादसौ, तद्गृहीत्वा करोद् विप्रो धनं भूमिगतं मुदा। तत्रानेन महापूजा दृष्ट्वा श्रीपौरुषोत्तमी, पुरुषोत्तममासश्च धनलोभेन संस्तुतः। पूजा दर्शनमाहात्म्यात् पुरुषोत्तमसंस्तवात्, पुरुषोत्तमसंस्तवात् धनलोभकृताद् वापि मृगतीर्थमुपागतः। दर्शनात् स्तवनाद् वापि धनलोभकृतादपि दुष्टशाखा मृगस्यापि जातं सत्तीर्थसेवनम्। किं पुनः श्रद्धया कर्तुर्दर्शनस्तवने मुने, पुरुषोत्तमदेवस्य सपत्नीकस्य सादरम्। नारद उवाच सुशीतलजले ब्रह्मन् स्निग्धच्छाये मनोहरे, सद्वृक्षमण्डितेरण्ये तत्स्थितेः कारणं वद। श्रीनारायण उवाच शृणु नारद वक्ष्यामि तुभ्यं शुश्रूषवे नघ। अत्रास्ति कारणं किञ्चित् श्रवणात् पापनाशनम्। यदा दाशरथी रामः सर्वार्थफलदायकः हतवान् रावणं दुष्टं, बद्ध्वा सेतुं महोदधौ। विभीषणाद्रुते तेन राक्षसा नावशेषिताः, ततो वह्निविशुद्धा सा जानकी स्वीकृताधुना। चतुर्मुखमहेशान पुरन्दर पुरस्सरैः, दशवक्त्रवधप्रीतैर् हे राम त्वं वरं वृणु। इत्युक्ते विवदद् रामो भक्तानामभयङ्करः, सुरा शृणुत मद्वाक्यं यदि देयो वरोऽधुना। अत्र ये वानराः शूरा रक्षोभिर्निहताश्च ते, सञ्जीवयततानाशु सुधावृष्ट्या ममाज्ञया। तथेत्युक्त्वा सुधावृष्ट्या वानरान् समजीवयन्, चतुर्मुखमहेशान् पुरन्दरपुरस्सराः। ततः सञ्जीविताः सर्वे वानरा जयशालिनः, अडुढौकन् रामभद्रे चिरं सुप्तोत्थिता इव। अथ पुष्पकमारुह्य वानरान् सर्वतस्थितान्, अजीगदत् सपत्नीकः प्रसन्नमुखपङ्कजः। श्रीराम उवाच हे सुग्रीव हनुमन्तौ, हे तारात्मज जाम्बवन्, मित्रकार्यं कृतं सर्वं भवद्भिः सह वानरैः। आज्ञापयन्तु तान् सर्वान् भवन्तो वानरानितः, भवदाज्ञापिताः सर्वे यथेष्टं यान्तु ते यतः। यत्र यत्र वने एते मामका दीर्घजीविनः, वसन्ति वानरास्तत्र वृक्षाः पुष्पफलान्विताः। नद्यो मृष्टलतावाथ शीतलं सुभगं सरः, न केऽपि दर्शयिष्यन्ति सर्वे यान्तु ममाज्ञया। अतो रामप्रभावेण यतो वानरजातयः, तत्र नद्यो मृष्टजलाः सरश्च सुभगं वने। लसत्फला महावृक्षाः पुष्पपल्लवसंयुताः, परन्तु सुखदुःखानि प्राक्तनाद् दृष्टजानि च। यत्र यत्र वसेज्जन्तुस्तत्र तत्रोपयान्ति हि, नाभुक्तं क्षीयते कर्म इति वेदानुशासनम्। अथासौ वानरस्तत्र ववृधे पर्वतोपमः, बृहच्छुत्रिट्समायुक्तो लोलुपो व्यचरत् वने। जन्मतस्तस्य वक्त्रे भूत् पीडा पित्तसमुद्भवा, यया सृक्ष्यवते वक्त्र वृणतश्च दिवानिशम्। अत्यन्तवेदनाविष्टो नात्तुं शक्तस्तु किञ्चन,
स च वानरचापल्याद् द्रुमेभ्यः सत्फलानि च लुनीयवदनाभ्यासे नीत्वा तत्याज भूरिशः नैकत्र पीडया स्थातुं शक्तोऽसौ वानरः क्वचित् वृक्षाद् वृक्षान्तरं गच्छन् मेने मृत्युं सुखावहं कदाचिदपतद्भूमौ विललापाति दुःखितः अरुरुदद्भग्नगात्रो नीरभ्रष्टो यथा झषः असौ क्षुत्रिट्समाविष्टः श्लथद्देहो गलन्मुखः पेतुर्दन्तास्तथा सर्वे व्रणरोगेण पीडिताः पूर्वजन्मकृतात् पापात् एवं दुःखमजीगमत् एवं प्रवर्तमानस्य निराहारस्य नित्यशः दैवयोगात् समागच्छन् मासः श्रीपुरुषोत्तमः तस्मिन्नपि तथैवास्ते शीतवातादिपीडितः कदाचित् बहुले पक्षे विचरन् गहने वने त्रिषितः कुण्डनिकटे नाशक्नोत्पातुमम्बुकम् क्षुधाविष्टोऽपि चापल्यात् तत्रोच्चैर्वृक्षमारुहत् वृक्षाद् वृक्षान्तरं गच्छन् मध्ये कुण्डमपि पतत् सचिराय निराहारः शिथिलेन्द्रियजर्जरः निर्बलः शिथिलप्राणः कुण्डप्रान्तमुपाश्रितः एवं दिनानि चत्वारि दशमे दिनतः कपेः गतानि लुण्ठतः कुण्डे मासे श्रीपुरुषोत्तमे पञ्चमे दिवसे प्राप्ते मध्यन्दिनगतिरवौ व्यसुः पपात तत्तीर्थे तोयक्लिन्नवपुः कपिः सतं देहं समुत्सृज्य विनिर्धूतमलाशयः सद्यो दिव्यवपुः प्रापो दिव्याभरणभूषितम् इन्दीवरदलश्यामं कोटिकन्दर्पसुन्दरम् स्फुरदरत्नकिरीटं च सुचारुझषकुण्डलं लसत्पीतपटं पुण्यं सदरत्नकटिमेखलं लसत्केयूरवलयं मुद्रिकाहारशोभितं नीलकुञ्चितसुस्निग्ध चिकुरावृतसन्मुखं तदानीमागमच्छीघ्रं विमानं वैष्णवाश्रितं भेरी मृदङ्गपटः वेणुवीणा बृहत्स्वनम् नृत्यदेवाङ्गनं दिव्यं गायद्गन्धर्वकिन्नरं तन्निरीक्ष्य महाभागो दिव्यदेहधरः कविः विस्मयं परमं यातु महापापस्य मे कुतः एतत् पुण्यतमस्यैव योग्यं वैमानिकं सुखम् अथ काचित् तदुपरि दधारच्छत्रमिन्दुभं चक्रतुश्चामरे तस्य काश्चिदप्सरसो मुदा काश्चित्ताम्बूलहस्ताश्च काश्चित् नृतुश्चाप्सराः काचिद्भृङ्गारकं हैमं स्वरधुनी वारिसंवृतं हस्ते कृत्वा पुरस्तस्थौ गीतवाद्यादितत्परम् एवं वैभवमालोक्य चित्रन्यस्त इवाभवत् किमेतत् केन पुण्येन ममापुण्यस्य दुर्मतेः नास्ति मे सुकृतं किञ्चित् येन यामि हरेः पदम्। श्रीनारायण उवाच इत्थं तर्कयतो बृहत्सुखनिधिं दिव्यं विमानं पुरु दृष्ट्वा विस्मितचेतसो हरिभटौ ज्ञात्वास्य हार्दं परम् बद्ध्वाग्रे करसम्पुटं सविनयं नत्वा तदीयं पदं वाक्यं सुन्दरमूचतुः कपिजनुस्त्यक्त्वा पुरः संस्थितम्। इति श्री बृहन्नारदीय पुराणे पुरुषोत्तममासमाहात्म्ये श्रीनारायण नारद संवादे कदर्योपाख्याने कपिजन्मनि विमानागमनं नामाष्टाविंशोऽध्यायः। श्री पुरुषोत्तमार्पणमस्तु।